श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम् मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः
पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेस्थितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम्। मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेस्थितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम्। मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेस्थितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द। श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम्। मार्कण्डेयुवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदैव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशा प्राणनिलयः प्राणान् रक्षतु मे हरिः आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु यायेतद्वज्रकवचमभेद्यं वेङ्कटेस्थितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः इति मार्कण्डेयकृतं श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्। गोविन्द गोविन्द।